अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। कोटा बूंदी ग्रीनफील्ड इत्येतस्य विमानपत्तनस्य अद्य भवेत् शिलान्यासः। प्रधानमन्त्री नरेन्द्र मोदी सम्बोधयेत् समारोहम्। लोकसभाध्यक्षः ओम बिड़लाः अथ केन्द्रीयोड्डयनमन्त्री राममोहन नायडुः अपि भवेताम् उपस्थितौ। पश्चिमबंगालस्य बीरभूम जनपदे आयोज्यमानां भाजपा इत्येतस्य दलस्य परिवर्तनयात्रामालक्ष्य तृणमूल कांग्रेस इति दलस्य कार्यकर्तृभिः कृतम् आक्रमणम्। विस्फोटकादीनि मारकयन्त्राणि स्थापयित्वा भाजपा कार्यकर्तृणः प्रति साक्रोशं धावनम्। तावत् भाजपा दलस्य सांसदः सौमित्र खां इत्येषः निर्वाचनायोगं प्रति प्रतिदेवनां पञ्जीकृतवान्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः ईरान देशाय सबलं कथनं संघर्षस्य समापनाय विना किमपि पणकं कुर्यात् आत्मसमर्पणं तेहरान इत्येतत्। अन्ते तावत् पर्थ क्रिकेट निकषस्पर्धायाः द्वितीये दिने ऑस्ट्रेलिया दलं शीघ्रमेव बहिष्कर्तुं क्रीडारणम् अवतरेत् भारतीय महिला दलम्। तावत् प्रथमे दिने ऑस्ट्रेलिया दलस्य 96 धावनाङ्केषु स्तोभत्रयम् अभवत्। भारतेन च प्रथमक्रमे 98,100 धावनाङ्काः समर्जिताः। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अपराह्ने बूंदी जनपदे कोटा बूंदी ग्रीनफील्ड एयरपोर्ट इत्येतस्य विमानपत्तनस्य शिलान्यासं कुर्यात्। सहैव कार्यक्रमस्थले नौनेरा परवन आकावद् बृहत् पेयजल परियोजनायै अपि भूमिपूजनं भवेत् इति। एतदवसरे कार्यक्रमे लोकसभाध्यक्षः ओम बिड़लाः, मुख्यमंत्री भजनलाल शर्मा, केन्द्रीय नागरिकोड्डयन मन्त्री राममोहन नायडू इत्येषः अपि उपस्थिताः भवेयुः। वित्तसङ्कल्पसत्रात् अनन्तरं तृतीयं सम्मेलनम् आयोजितम् अभवत्, यद्धि कृषि ग्रामीण कायाकल्पाधारितम् अवर्तत। अत्र सम्मेलने कृषक, मत्स्य, पशुपालक, कृषि स्टार्टअप इत्यादि क्षेत्रेण सम्बद्धाः जनाः सम्मिलिताः अभवन्। तावत् प्रधानमन्त्री नरेन्द्र मोदी अपि एतस्मिन् सम्मेलने उपस्थितः जातः। असौ गुणवत्ता संवलितानां कृष्युत्पादानां संवर्धनाय सविशेषं प्रतिपादयन् कथितवान् यत् प्रशासनस्य लक्ष्यं देशे सस्यानां विविधीकरणे अस्ति। केवल एक ही फसल पर टिके रखना किसान के लिए जोखिम भरा है। इससे आय के विकल्प भी सीमित हो जाते हैं। इसलिए हम क्रॉप डाइवर्सिफिकेशन पर फोकस कर रहे हैं। इसके अलावा नेशनल मिशन ऑन एडिबल ऑयल्स एंड पल्सेस, नेशनल मिशन ऑन नेचुरल फार्मिंग, ये सभी एग्रीकल्चर सेक्टर की ताकत बढ़ा रहा है। साथियों, आप भी जानते हैं एग्रीकल्चर स्टेट सब्जेक्ट है। राज्यों का भी एक बड़ा एग्रीकल्चर बजट होता है। राज्य का भी एक एक पैसा जो गांव के लिए, किसान के लिए तय हुआ है, वो सही उपयोग हो। हमें बजट प्रावधानों को जिला स्तर तक मजबूत करना होगा। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः ह्यः प्रभृति मार्च मासस्य 8 दिनाङ्कं यावत् पूर्वोत्तरस्य नागालैंड, मिजोरम, त्रिपुरा इति राज्यत्रयस्य यात्रायाम् अस्ति। उपराष्ट्रपतिः ह्यः नागालैंड विश्वविद्यालयस्य लुमामी परिसरे आयोजिते 8म दीक्षान्त समारोहे मुख्यातिथिरूपेण सम्मिलितः अभवत्। तत्र च छात्रेभ्यः उपाधिपत्राणि अपि असौ प्रदत्तवान्। एतस्मिन् अवसरे असौ समारोहं सम्बोधयन् नागालैंड राज्यस्य प्रकृतिसंस्कृत्योः प्रशंसां कृतवान्। उपराष्ट्रपतिः उक्तवान् यत् यदा वयं विकसित भारतस्य वार्तां कुर्मः तदा एतस्मिन् विकसित नागालैंड इत्यपि सम्मिलितं स्यात्। In the today's world, you have to be united more to achieve more. When we talk about the Viksit Bharat, that includes Viksit Nagaland. Every state has to develop, every state has to contribute.
then the nation march ahead in the global stage. Yeah, university's greatest achievement is not only the knowledge it stores, but also the leaders it creates. We are going to be the leaders of the character that embody the excellence they pursue, contributions they make to the society are the measures of the success of any university. नवदिल्ल्याः इंडिया इंटरनेशनल सेंटर इत्यत्र सतत जलोर्जा स्वास्थ्य पर्यावरण संबद्धस्य नेक्सिस इत्यस्य कृते द्वितीयस्य वाटर ट्रांसवर्सलिटी ग्लोबल अवार्ड्स इत्येतस्य पुरस्कार समारोहस्य आयोजनम् अभवत्। एतस्मिन् आयोजने जलोर्जा स्वास्थ्य पर्यावरणैः सम्बद्धेषु वैश्विक समाह्वानेषु गंभीरा चर्चा जाता। एतस्मिन् कार्यक्रमे प्रायः 30 देशानां प्रतिनिधयः प्रतिभागितां कृतवन्तः, यस्मिन् मुख्यातिथित्वेन लोकसभाध्यक्षः ओम बिड़लाः सम्मिलितः अभवत्। पुरस्कार समारोहे लोकसभाध्यक्षः प्रधानमन्त्री नरेंद्र मोदिनः जलोर्जा पर्यावरण संबद्ध कार्यनीतीन् उल्लेखितवान्। हमारी जीवन शैली पर्यावरण के अनुकूल जीवन शैली होना चाहिए और वैश्विक मंचों पर भी प्रधानमंत्री जो संदेश दिया है, चाहे P20 हो, वहां भी हमने चर्चा की, तो यही चर्चा की कि हमको सबको साझे प्रयास करने होंगे और साझे प्रयास में पर्यावरण के अनुकूल जीवन शैली जीनी पड़ेगी, जब हम पर्यावरण को, जलवायु को सुरक्षित रख पाएंगे। केंद्रीय गृहमंत्री अमित शाहः गतदिने ओडिशा राज्यस्य कटकस्थले CISF इत्येतस्य केंद्रीय औद्योगिक सुरक्षा बलस्य 57तमं स्थापना दिवस समारोहं संबोधितवान्। खारवेल क्षेत्रीय प्रशिक्षण केंद्रे आयोजिते एतस्मिन् समारोहे अमित शाहेन केंद्रीय औद्योगिक सुरक्षा बलस्य उपलब्धयः प्रशंसिताः। सैनिकानां समर्पणं च संस्मर्य गृहमंत्री भविष्यगतानां योजनानामपि घोषणां कृतवान्। गृहमंत्री सबलं कथितवान् यत् ऐषमः मार्च मासान्तं यावत् देशः नक्सलवाद मुक्तः भविष्यति इति। नरेंद्र मोदी सरकार का एक संकल्प है कि 31/3/2026 को हम इस देश को नक्सलवाद से मुक्त कर देंगे और उसमें भी CISF का बहुत बड़ा योगदान है। ओडिशा हो, छत्तीसगढ़ हो या तेलंगाना हो, सभी जगह पे CISF में ने नक्सल अभियान के उन्मूलन में एक प्रकार से अपनी भूमिका निभाई है। रक्षा मंत्री राजनाथ सिंहः गतदिने कोलकाता नगरे आयोजिते सागर संकल्प सम्मेलन इत्यत्र सम्मेलने सम्मिलितः अभवत्। सम्मेलनं संबोधयन् असौ उक्तवान् यत् मध्यपूर्ववर्ती क्षेत्रे स्थितिः समीचीना नास्ति। एतस्य साक्षात् दुष्प्रभावः तैलवातीन्धनापूर्ति श्रृंखलायां भवति। राजनाथ सिंहः कथितवान् यत् वैश्विक संघर्षेण अनिश्चिततायाः साक्षात् प्रभावः अर्थव्यवस्थायाम् अथ वैश्विक व्यापार क्षेत्रे भवति। पश्चिम बंगालस्य बीरभूम जनपदे आयोज्यमानां भाजपा इत्येतस्य दलस्य परिवर्तन यात्राम् आलक्ष्य तृणमूल कांग्रेस इति दलस्य कार्यकर्तृभिः आक्रमणं कृतम्। भाजपा इत्येतस्य दलस्य परिवर्तन यात्रावधौ विस्फोटकादीनि मारकयन्त्राणि स्थापयित्वा भाजपा कार्यकर्तृणः प्रति साक्रोशं धावितवन्तः। ते विद्रोहिणः। तावत् राज्यप्रशासनेन एतस्मिन् घटनाक्रमे कथमपि कार्याचरणं नैव कृतम् इति निध्याय भाजपादलस्य सांसदः सौमित्र खां इत्येषः निर्वाचनायोगं प्रति प्रतिदेवनां पञ्जीकृतवान्। आगामि केरल विधानसभा निर्वाचनमुद्दिश्य समाचर्यमाणां सज्जतां समीक्षार्थं मुख्यः निर्वाचनायुक्तः ज्ञानेशकुमारः केरल राज्यं गतः अस्ति। तत्र कोच्चिस्थले राजनीतिकदलैः समं समुपवेशनं समाचर्य असौ केरल विधानसभा निर्वाचनानां सज्जताः समीक्षितवान्। अत्रान्तरे मुख्य निर्वाचनायुक्तः सकलानि अपि दलानि आश्वासितवान् यत् निर्वाचनं निष्पक्ष स्वतन्त्र पारदर्शिरीत्या च भविष्यति।
सममेव ज्ञानेशकुमारः एतदपि सुनिश्चेतुं दलानि कथितवान् यत् केरलराज्यस्य निर्वाचनं देशाय विश्वाय च आदर्शभूतं भवेत्। उत्तराखण्ड राज्यस्य अल्मोड़ा जनपदे स्थिते रानीखेत इत्यत्र भारत-जापान-देशयोः संयुक्तसैन्याभ्यासस्य धर्म गार्डियन् इत्येतस्य 7तमं संस्करणं समायोज्यमानमस्ति। एतस्य संयुक्तसैन्याभ्यासस्य उद्देश्यं परिवर्तमानानां वैश्विकसुरक्षासमाह्वानानाम् अथ आतङ्कवादस्य दुष्प्रभावं ध्यात्वा द्वयोः देशयोः सेनानां मध्ये समन्वयस्य सामरिकसहयोगस्य च इतोपि सुदृढीकरणम् अस्ति। अत्र संयुक्तसैन्याभ्यासे भारत-जापान-देशयोः आहत्य 44,200 सैनिकाः सहभागितां समाचरन्ति। उत्तराखण्डस्य विश्वप्रसिद्धायै चतुर्धामयात्रायै अन्तर्जालमाध्यमेन पञ्जीकरणं ह्यः प्रभृति आरब्धम्। श्रद्धालवः विभागस्य आधिकारिकेण अन्तर्जालीयसङ्केतेन रजिस्ट्रेशन् touristcare.uk.gov.in अथ तदीयेन टूरिस्ट केयर उत्तराखण्ड इत्येतेन अणुतन्त्रांशेन स्वकीयं पञ्जीकरणं कर्तुम् अर्हन्ति। ऐषमः इयं यात्रा एप्रिल मासस्य 19 दिनाङ्कतः आरभते। एतस्मिन् दिवसे एव यमुनोत्री गङ्गोत्री धाम्नोः कपाटानि श्रद्धालुभ्यः अनावृतानि करिष्यन्ते। अथापि केदारनाथ धाम कपाटानि एप्रिल मासस्य 22 दिनाङ्के बद्रीनाथ धाम कपाटानि च एप्रिल मासस्य 23 दिनाङ्के अनावृतानि करिष्यन्ते। चतुर्धाम यात्रायै आगन्तुकेभ्यः समस्त श्रद्धालुभ्यः पञ्जीकरणम् अनिवार्यम् अस्ति। पञ्जीकरणप्रक्रियां सरलां विधातुमेव भारतीय श्रद्धालुभ्यः आधारसङ्ख्यया विदेशी श्रद्धालुभ्यः च ईमेल इति अन्तर्जालीय परिज्ञया पञ्जीकरणस्य सुविधा उपलब्धा अस्ति। ये श्रद्धालवः अन्तर्जालमाध्यमेन पञ्जीकरणं न कर्तुम् अर्हेयुः तेभ्यः एप्रिल मासस्य 17 दिनाङ्कतः साक्षात् पञ्जीकरणस्य सुविधा अपि उपलब्धा कारयेत्। विदेशवार्तायां संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येतस्य ईरान देशाय सबलं कथनमस्ति यत् संघर्षस्य समापनाय विना किमपि पणं कुर्यात् आत्मसमर्पणं तेहरान इत्येतत्। भूतपूर्वस्य रैपर इत्येतस्य बलेन्द्र शाहस्य राष्ट्रिय स्वतन्त्रदलं तत्रत्य निर्वाचने विजेतुमस्ति यद्धि मतगणनायाम् अग्रे अस्ति। तत्रैव संयुक्तराज्यामेरिकादेशेन वैश्विकस्तरे तैलमूल्यानि नियन्त्रितुं भारतात् सहयोगः याचितः अस्ति। समुद्रे निरुद्धस्य रूसदेशस्य तैलक्रयणार्थम् अनुरोधः कृतः एतस्मिन् क्रमे। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।